विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभु भूतकृत भूतवृद्भावो भूतात्मा भूतभावना भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवः स्थाणुः भूतादिर्निर्धिर्व्ययः शम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महाश्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मत्प्रभुः विश्वकर्मा मनुस्तष्टा स्थविष्ठस्थविरो ध्रुवः अग्राह्यः शाश्वतो कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रीककुब्धामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेघावी विक्रमः क्रमः अनुत्तमो दुराघर्षः कृतज्ञः कृत्तिरात्मवान् सुरेशः शरणं शर्मा विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिर्जितः वृषाकपिर्मेयात्मा सर्वयोगविनिश्रितः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवा अमृतः शाश्वतस्थाणुर्वरारोहो महातपः सर्वगः सर्वविद्भानुर्विश्वक्षेणो जनार्दनः वेदो वेदविद्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्द्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुर्मोघः शुचिरुर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वैद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाधुतिः अनिर्देश्य वपुः श्रीमान् मे आत्मा महाधृधिक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजागोत्तमः हिरण्याभः सूतपः पद्मनाभः प्रजापतिः अमृत्युः सर्वदिक्शृङ्गः सङ्घातः सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो धामा सत्यः सत्यपराक्रमः निमिषो निमिषः सग्वी वाचस्पतिरुदारधिः अग्रणी ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहः संवर्तको वह्नि रनिलो रननीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग् विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जनुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजो धृतिधरः प्रकाशात्मा प्रतापनः हृदयः स्पष्टाक्षरो मन्त्रः चन्द्रान् शूरभास्करधुतिः अमृतांशुद्भवो भानुः
शशबिन्दुः सुरेश्वरः औषधं जगतः सेतु सत्यधर्मे पराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभु युगादिकृत्योगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपान्निधिर्निष्ठानः मप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्धधरो धूर्यो वर्धो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः सतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोर्विन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिरिद्धितो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शर्भो भीमा शमयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् शमितिञ्जयः विक्षरो रोहितो मार्गो हेतुदारमोदरः सः महीधरो महाभागो वेगवान् मिताशनः उद्भवः क्षोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्धि परम अस्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो वीरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्धोक्षजः ऋतुसुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरः स्थाणुः प्रमाणं बीजं व्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्थविष्टो भूद्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं शतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुब्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृतः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सदसच्छरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृते लक्षणः गभस्तिनेमि सत्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतपः सोमः पुरुजित पुरुषोत्तमः विनयो जय सत्यसंघो दासार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिर्नन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्यो जितामृतः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मातिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदाः स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर्
दारुणो द्रविणाप्रद दिवस्पृक् सर्वदृग्व्यासो वाचस्पतिर्योनिज त्रिशामा सामगः सामा निर्वाणं भेषजम्भिषक् सन्न्यासकृच्छमा शान्तो निष्ठा शान्तिपरायणं शुभाङ्गः शान्तिदा स्रष्टा कुमुदः कुवलेशया गोहितो गोपतिर्गोप्ता वृषभाक्षो विष्प्रिय अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवा श्रीवत्सवक्षा श्रीवासा श्रीपतिः श्रीमतांबर श्रीधः श्रीशः श्रीनिवास श्रीनिधि श्रीविभावना श्रीधर श्रीकर श्रेय श्रीमालोकत्रयाश्रय स्वक्षा स्वंगा शतानंदो नंदी ज्योतिर्गणेश्वर विजितात्मा विधेयात्मा सत्कीर्ति छिन्न संशय उदीर्णः सर्वतश्च क्षुर्निशः शाश्वती स्थिरा भूषयो भूषणो भूतिर् विशोका शोकनाशना अर्चिस्मानर्चिता कुंभो विशुद्धात्मा विशोधना अनिरुद्धो प्रतिरथ प्रद्युम्नो मिति विक्रम कालनेमि निहावीर शौर्य शूरजनेश्वर त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरि कामदेवः कामपालः कामी कान्ता कृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जय ब्रह्माण्यो ब्रह्माकृत ब्रह्मा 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 विवर्धन ब्रह्माविद् ब्रह्मणो ब्राह्मणी ब्रह्माज्ञो ब्राह्मणः प्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः अस्तव्य अस्तप्रिय अस्तोत्रम् स्तुति स्तोतारन् प्रियः पूर्णः पूरिता पुण्यः पुण्यकीर्तिर्नामय मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वासुर्वसुमनः हविः सद्गतिः सद्कृतिः सत्ता सद्भूतिः सत्यपरायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथापिराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिर्व्यक्तः शतमूर्तिः शताननः एकोनैकः सवाकः किं यत्तत् पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तिवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्देनान्दगी वीरः विषमः शून्यो धृताशीरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो धूतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहु चतुर्व्यूहा चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अक्रोवजासनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुर्क्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधि कुमुदः कुन्दरः कुन्दः पर्जन्य पावनो नीलः अमृताशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधो दुम्परो स्वत्तथ चानुरान्ध्र निषूदनः सहस्रार्ची सप्तजिह्वः सप्तधा सप्तवाहनः अमूर्तिर्नधोचिन्त्यो भयकृद् भयनाशनः अनुर्बृहत्कृशः स्थूलो गुणर्भिर्निर्गुणो महान् अधृतः स्वधृतः स्वास्य
प्राङ्गवंशो वंशवर्धनः भारभृतकथितो योगी योगी सः सर्वकामदः आश्रमाश्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मे परायणः अभिप्रायः प्रियार्योर्यः प्रियकृत प्रीतिवर्धनः विहाय स गतिर्ज्योति सुरुचिर्हुतभुग् विभु रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुत भुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णः सदामर्षि लोकधिष्ठानमद्भुतः सनातनतमः कपिलः कपिर्व्ययः स्वस्तिदः स्वस्तिकृत्वस्ति स्वस्तिद्भुग् स्वस्तिर्दक्षिणः अरौद्रः कुण्डलीचक्री विक्रम्योर्जितशासनः शब्दातिगः शब्दशः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिनान्वरः विद्युत्मो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवेनः पर्यवस्थितः अनन्तरूपोऽनन्तः श्रीर्जितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन्मादिर् भीमो भीम पराक्रमः आधारनीलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवःपनः प्रमाणं प्राणनीलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिगा भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत यज्ञगुह्या मन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितिसः पापनाशनः शङ्खभृद्नन्दकी चक्री सारङ्गधन्वा गदाधरः रथाङ्गपाणिर्क्षोभ्यः सर्वप्रहरेणायुधः श्रीसर्वप्रहरेणायुधः ॐ नमः इति वनमाली गदी श्राङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णु वासुदेवो अभिरक्षतु ॐ नमः इति।